पावनो नीलः अमृतांशो अमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभा सुरता सिद्धः शत्रुजी शत्रुतापनः न्यग्रदोदुम्बरो श्वेतः चाणूरान्द्राविशूदनः सहस्रार्ची सप्तजिह्वा सप्तैद सप्तवाहनः अमूर्तिरनगो चिञ्चो वैकृद्वैनाशनः अनुर्बृहत्कृशः स्थूलगुणर्भु निर्गुणो महान् अधृता स्वधृता स्वांसः प्राग्वंशो वंशवर्धनः भारभृत्करीतो योगी योगीशः सर्वकामदः आश्रमणश्रमणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिरुहुत भुग्विभुः रविर्विरोचनः सूर्यः सवितार्विलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकदो उग्रजः अनिर्विण्य सदा महर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदा स्वस्तिकृ स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रमोर्जितः शासनः शब्दादिका शब्दसः शिशिरशर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षिमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दृक्षितिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणस्तन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीः जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्पूर्ववो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन जन्मादि भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रजागरः ऊर्ध्वगस्पदाचारः प्राणधः प्रणवपणः प्रमाणं प्राणनिलया प्राणधृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्सुरुस्तारः सपिता प्रपितामहः यज्ञो यज्ञपतिर्विश्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकी नन्दन स्रष्टाक्षितीश पापनाशनः शङ्खभृत् नन्दकी चक्रीशान्यधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः शङ्खभृत् नन्दकी चक्रीशान्यधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्री सर्वप्रहरणायुध सर्वप्रहरणायुधवों नम इति वनमाली गदीशाङ्गी शङ्की शक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्की शक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्की शक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवोऽभिरक्षतु శ్రీ విష్ణు సహస్రనామ పారాయణం రెండోసారి పారాయణం కంప్లీట్ అయిపోయింది. మూడోసారి పారాయణం. జై శ్రీమన్నారాయణ. జై జై శ్రీమన్నారాయణ. జై